श्रीगणेशाय नमः। अथ श्री महामृत्युंजय कवच। भैरव उवाच शृणुष्व परमेशानि कवचं मन्मुखोदितं महामृत्युंजयस्यास्य न देयं परमाद्भुतं यं धृत्वा यं पठित्वा च श्रुत्वा च कवचोत्तमं त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरी तदेव वर्णयिष्यामि तव प्रीत्या वरानने। तथापि परमं तत्त्वं न दातव्यं दुरात्मने। विनियोगः अस्य श्री महामृत्युंजय कवचस्य श्री भैरव ऋषिः गायत्री छन्दः श्री महामृत्युंजयो महारुद्रो देवता। ओम बीजं जूम शक्तिः सह कीलकं हौमिति तत्त्वं चतुर्वर्गसाधने मृत्युंजय कवचपाठे विनियोगः। ॐ चन्द्रमण्डलमध्यस्थं रुद्रं भाले विचिन्त्यतं तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति। ॐ जूं सः हौं शिरः पातु देवो मृत्युंजयो मम। ॐ श्रीं शिवो ललाटं मे। ॐ हौं भ्रुवौ सदाशिवः नीलकण्ठोऽवतान्नेत्रे कपर्दीमेवताच्छ्रुति त्रिलोचनोऽवताद्गण्डौ नासां मे त्रिपुरान्तकः। मुखं पीयूषघटभृत् ओष्ठौ मे कृत्तिकाम्बरः हनुं मे हाटकेशनो मुखं बटुकभैरवः कन्धरां कालमथनो गलं गणप्रियोऽवतु स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु नखान्मे गिरिजानाथः पायादङ्गुलिसंयुतान् स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम कुक्षिं कुबेरवरदः पार्श्वौ मे मारशासनः सर्वः पातु तथा नाभिं शूलीपृष्ठं ममावतु शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पायात् ऊरू मेन्धकघातकः जागरूकोऽवताज्जानु जङ्घे मे कालभैरवः गुल्फोपायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु पादादिमूर्धपर्यन्तम् अघोरः पातु मे सदा शिरसः पादपर्यन्तं सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः पूर्वे बलविकरणो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथो ह्युत्तरे मां मनोन्मनः ऐशान्यामीश्वरः पायात् आग्नेयामग्निलोचनः नैररित्यां शम्भुरभ्यान्मां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दशदिक्षु सदा पातु महामृत्युञ्जयश्च मां रणे राजकुले द्यूते विषमे प्राणसंशये पायात् ॐ जूं महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु
सायं सर्वेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रि महादेवो निशान्ते मां महोमयः सर्वदा सर्वतः पातु ॐ जुं सः मृत्युञ्जयः इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभम् सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदैवतं य इदं च पठेन्मन्त्री कवचं वार्चयेत्ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः रणे धृत्वा चरेद्युद्धं हत्वा शत्रूञ्जयं लभेत् जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखी पुनः महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात् सर्वं तत्प्रशमं याति मृत्युञ्जयप्रसादतः धनं पुत्रान् सुखं लक्ष्मीम् आरोग्यं सर्वसम्पदः प्राप्नोति साधकः सद्यो देवी सत्यं न संशयः इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिवत् श्रीमहामृत्युञ्जय देवाय नमः। अथ श्रीकालभैरवाष्टकम् देवराजसेव्यमान पावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथकालभैरवं भजे भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथकालभैरवं भजे शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथकालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिक्वणन् मनोज्ञहेमकिङ्किणीलसत्कटिं काशिकापुराधिनाथकालभैरवं भजे धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथकालभैरवं भजे रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालदंष्ट्रमोक्षणं काशिकापुराधिनाथकालभैरवं भजे अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकाधरं काशिकापुराधिनाथकालभैरवं भजे भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं
नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथ कालभैरवं भजे। कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनम् शोकमोहदैन्यलोभकोपतापनाशनम् ते प्रयान्ति कालभैरवाङ्घ्रिसंनिधिं ध्रुवम्। भैरव उवाच शृणुष्व परमेशानि कवचं मन्मुखोदितं महामृत्युञ्जयस्यास्य न देयं परमाद्भुतं यं धृत्वा यं पठित्वा च श्रुत्वा च कवचोत्तमं त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरी तदेव वर्णयिष्यामि तव प्रीत्या वरानने। तथापि परमं तत्त्वं न दातव्यं दुरात्मने। विनियोगः अस्य श्री महामृत्युञ्जय कवचस्य श्री भैरव ऋषिः गायत्री छन्दः श्री महामृत्युञ्जयो महारुद्रो देवता ॐ बीजं जूं शक्तिः सह कीलकं हौमिति तत्त्वं चतुर्वर्गसाधने मृत्युञ्जय कवचपाठे विनियोगः। ॐ चन्द्रमण्डलमध्यस्थं रुद्रं भाले विचिन्त्यतं तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति। ॐ जूं सह हौं शिरः पातु देवो मृत्युञ्जयो मम। ॐ श्रीं शिवो ललाटं मे ॐ हौं भ्रुवौ सदाशिवः नीलकण्ठोऽवतान्नेत्रे कपर्दीमेवताच्छ्रुति त्रिलोचनोऽवताद्गण्डौ नासां मे त्रिपुरान्तकः मुखं पीयूषघटभृत् ओष्ठौ मे कृत्तिकाम्बरः हनुं मे हाटकेशनो मुखं बटुकभैरवः कन्धरां कालमथनो गलं गणप्रियोऽवतु स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु नखान्मे गिरिजानाथः पायादङ्गुलिसंयुतान् स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम कुक्षिं कुबेरवरदः पार्श्वौ मे मारशासनः सर्वः पातु तथा नाभिं शूलीपृष्ठं ममावतु शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पायात् ऊरू मेन्धकघातकः जागरूकोऽवताज्जानु जङ्घे मे कालभैरवः गुल्फोपायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु पादादिमूर्धपर्यन्तम् अघोरः पातु मे सदा शिरसः पादपर्यन्तं सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः पूर्वे बलविकरणो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथो ह्युत्तरे मां मनोन्मनः ऐशान्यामीश्वरः पायात् आग्नेयामग्निलोचनः नैररित्यां शम्भुरव्यान्मां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दश दिक्षु सदा पातु महामृत्युञ्जयो
मृत्युञ्जयश्च मां रणे राजकुले द्यूते विषमे प्राणसंशये पायात् ॐ जुं महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सर्वेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रि महादेवो निशान्ते मां महोमयः सर्वदा सर्वतः पातु ॐ जुं सौः मृत्युञ्जयः इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभम् सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदैवतं य इदं च पठेन्मन्त्री कवचं वार्चयेत् ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः रणे धृत्वा चरेद्युद्धं हत्वा शत्रूञ्जयं लभेत् जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखी पुनः महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात् सर्वं तत्प्रशमं याति मृत्युञ्जयप्रसादतः धनं पुत्रान् सुखं लक्ष्मीं आरोग्यं सर्वसम्पदः प्राप्नोति साधकः सद्यो देवी सत्यं न संशयः इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिवत् श्रीमहामृत्युञ्जय देवाय नमः। अथ श्रीकालभैरवाष्टकम् देवराजसेव्यमान पावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथकालभैरवं भजे भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथकालभैरवं भजे शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथकालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिक्वणन् मनोज्ञहेमकिङ्किणीलसत्कटिं काशिकापुराधिनाथकालभैरवं भजे धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथकालभैरवं भजे रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालदंष्ट्रमोक्षणं काशिकापुराधिनाथकालभैरवं भजे अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनं
अष्टसिद्धिदायकं कपालमालिकाधरं काशिकापुराधिनाथ कालभैरवं भजे। भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं। नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथ कालभैरवं भजे। कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनम्। शोकमोहदैन्यलोभकोपतापनाशनम् ते प्रयान्ति कालभैरवाङ्घ्रिसंनिधिं ध्रुवम्। भैरव उवाच शृणुष्व परमेशानि कवचं मन्मुखोदितं महामृत्युञ्जयस्यास्य न देयं परमाद्भुतं। यं धृत्वा यं पठित्वा च श्रुत्वा च कवचोत्तमं त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरी। तदेव वर्णयिष्यामि तव प्रीत्या वरानने। तथापि परमं तत्त्वं न दातव्यं दुरात्मने। विनियोगः अस्य श्री महामृत्युञ्जयकवचस्य श्रीभैरवऋषिः। गायत्री छन्दः श्रीमहामृत्युञ्जयो महारुद्रो देवता। ॐ बीजं जूं शक्तिः सह कीलकं हौमिति तत्त्वं चतुर्वर्गसाधने मृत्युञ्जय कवचपाठे विनियोगः। ॐ चन्द्रमण्डलमध्यस्थं रुद्रं भाले विचिन्त्यतं तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति। ॐ जूं सः हौं शिरः पातु देवो मृत्युञ्जयो मम। ॐ श्रीं शिवो ललाटं मे। ॐ हौं भ्रुवौ सदाशिवः। नीलकण्ठोऽवतान्नेत्रे कपर्दीमेवताच्छ्रुति। त्रिलोचनोऽवताद्गण्डौ नासां मे त्रिपुरान्तकः। मुखं पीयूषघटभृत् ओष्ठौ मे कृत्तिकाम्बरः। हनुं मे हाटकेशनो मुखं बटुकभैरवः। कन्धरां कालमथनो गलं गणप्रियोऽवतु। स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु। नखान्मे गिरिजानाथः पायादङ्गुलिसंयुतान्। स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम। कुक्षिं कुबेरवरदः पार्श्वौ मे मारशासनः। सर्वः पातु तथा नाभिं शूलीपृष्ठं ममावतु। शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः। कटिं कालान्तकः पायात् ऊरू मेन्धकघातकः। जागरूकोऽवताज्जानु जङ्घे मे कालभैरवः। गुल्फोपायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु। पादादिमूर्धपर्यन्तम् अघोरः पातु मे सदा। शिरसः पादपर्यन्तं सद्यो जातो ममावतु। रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः। पूर्वे बलविकरणो दक्षिणे कालशासनः। पश्चिमे पार्वतीनाथो ह्युत्तरे मां मनोन्मनः। ऐशान्यामीश्वरः पायात्
आग्नेयामग्निलोचनः नैररित्यां शम्भुरव्यान्मां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दश दिक्षु सदा पातु महामृत्युञ्जयश्च मां रणे राजकुले द्यूते विषमे प्राणसंशये पायात् ॐ जुं महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सर्वेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मां महोमयः सर्वदा सर्वतः पातु ॐ जुं सः मृत्युञ्जयः इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभम् सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदैवतं य इदं च पठेन्मन्त्री कवचं वार्चयेत्ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः रणे धृत्वा चरेद्युद्धं हत्वा शत्रूञ्जयं लभेत् जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखी पुनः महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात् सर्वं तत्प्रशमं याति मृत्युञ्जयप्रसादतः धनं पुत्रान् सुखं लक्ष्मीम् आरोग्यं सर्वसम्पदः प्राप्नोति साधकः सद्यो देवी सत्यं न संशयः इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिवत् श्रीमहामृत्युञ्जय देवाय नमः। अथ श्रीकालभैरवाष्टकम् देवराजसेव्यमान पावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथकालभैरवं भजे भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथकालभैरवं भजे शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथकालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिक्वणन् मनोज्ञहेमकिङ्किणीलसत्कटिं काशिकापुराधिनाथकालभैरवं भजे धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथकालभैरवं भजे रत्नपादुकाप्रभाभिरामपादयुग्मकं
नित्यमद्वितीयमिष्टदैवतं निरञ्जनम् मृत्युदर्पनाशनं करालदंष्ट्रमोक्षणम् काशिकापुराधिनाथ कालभैरवं भजे अट्टहासभिन्नपद्मजाण्डकोशसन्ततिम् दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकाधरम् काशिकापुराधिनाथ कालभैरवं भजे भूतसङ्घनायकं विशालकीर्तिदायकम् काशीवासलोकपुण्यपापशोधकं विभुम् नीतिमार्गकोविदं पुरातनं जगत्पतिम् काशिकापुराधिनाथ कालभैरवं भजे कालभैरवाष्टकं पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनम् शोकमोहदैन्यलोभकोपतापनाशनम् ते प्रयान्ति कालभैरवाङ्घ्रिसंनिधिं ध्रुवा भैरव उवाच शृणुष्व परमेशानि कवचं मन्मुखोदितं महामृत्युञ्जयस्यास्य न देयं परमाद्भुतं यं धृत्वा यं पठित्वा च श्रुत्वा च कवचोत्तमं त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरी तदेव वर्णयिष्यामि तव प्रीत्या वरानने तथापि परमं तत्त्वं न दातव्यं दुरात्मने विनियोगः अस्य श्री महामृत्युञ्जय कवचस्य श्री भैरव ऋषिः गायत्री छन्दः श्री महामृत्युञ्जयो महारुद्रो देवता ॐ बीजं जूं शक्तिः सह कीलकं हौमिति तत्त्वं चतुर्वर्गसाधने मृत्युञ्जय कवचपाठे विनियोगः ॐ चन्द्रमण्डलमध्यस्थं रुद्रं भाले विचिन्त्यतं तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति ॐ जूं सह हौं शिरः पातु देवो मृत्युञ्जयो मम ॐ श्रीं शिवो ललाटं मे ॐ हौं भ्रुवौ सदाशिवः नीलकण्ठोऽवतान्नेत्रे कपर्दीमेवताच्छ्रुति त्रिलोचनोऽवताद्गण्डौ नासां मे त्रिपुरान्तकः मुखं पीयूषघटभृत् ओष्ठौ मे कृत्तिकाम्बरः हनुं मे हाटकेशनो मुखं बटुकभैरवः कन्धरां कालमथनो गलं गणप्रियोऽवतु स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु नखान्मे गिरिजानाथः पायादङ्गुलिसंयुतान् स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम कुक्षिं कुबेरवरदः पार्श्वौ मे मारशासनः सर्वः पातु तथा नाभिं शूलीपृष्ठं ममावतु शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पायात् ऊरू मेन्धकघातकः जागरूकोऽवताज्जानु जङ्घे मे कालभैरवः गुल्फोपायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु पादादिमूर्धपर्यन्तम् अघोरः पातु मे सदा शिरसः पादपर्यन्तं सद्यो जातो ममावतु
रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः पूर्वे बलविकरणो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथो ह्युत्तरे मां मनोन्मनः ऐशान्यामीश्वरः पायात् आग्नेयामग्निलोचनः नैररित्यां शम्भुरभ्यान्मां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दश दिक्षु सदा पातु महामृत्युञ्जयश्च मां रणे राजकुले द्यूते विषमे प्राणसंशये पायात् ॐ जुं महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सर्वेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मां महोमयः सर्वदा सर्वतः पातु ॐ जुं सौः मृत्युञ्जयः इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभम् सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदैवतं य इदं च पठेन्मन्त्री कवचं वार्चयेत्ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः रणे धृत्वा चरेद्युद्धं हत्वा शत्रूञ्जयं लभेत् जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखी पुनः महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात् सर्वं तत्प्रशमं याति मृत्युञ्जयप्रसादतः धनं पुत्रान् सुखं लक्ष्मीम् आरोग्यं सर्वसम्पदः प्राप्नोति साधकः सद्यो देवी सत्यं न संशयः इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिवत् श्रीमहामृत्युञ्जय देवाय नमः। अथ श्री कालभैरवाष्टकम्। देवराजसेव्यमान पावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथकालभैरवं भजे भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथकालभैरवं भजे शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयम् भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथकालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिक्वणन् मनोज्ञहेमकिङ्किणीलसत्कटिं काशिकापुराधिनाथकालभैरवं भजे धर्मसेतुपालकं त्वधर्ममार्गनाशकं
कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलम् काशिकापुराधिनाथ कालभैरवं भजे रत्नपादुकाप्रभाभिरामपादयुग्मकम् नित्यमद्वितीयमिष्टदैवतं निरञ्जनम् मृत्युदर्पनाशनं करालदंष्ट्रमोक्षणम् काशिकापुराधिनाथ कालभैरवं भजे अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकाधरं काशिकापुराधिनाथ कालभैरवं भजे भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथ कालभैरवं भजे कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनम् शोकमोहदैन्यलोभकोपतापनाशनम् ते प्रयान्ति कालभैरवाङ्घ्रिसंनिधिं ध्रुवम् भैरव उवाच शृणुष्व परमेशानि कवचं मन्मुखोदितं महामृत्युञ्जयस्यास्य न देयं परमाद्भुतं यं धृत्वा यं पठित्वा च श्रुत्वा च कवचोत्तमं त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरी तदेव वर्णयिष्यामि तव प्रीत्या वरानने तथापि परमं तत्त्वं न दातव्यं दुरात्मने विनियोगः अस्य श्री महामृत्युञ्जय कवचस्य श्री भैरव ऋषिः गायत्री छन्दः श्री महामृत्युञ्जयो महारुद्रो देवता ॐ बीजं जूं शक्तिः सह कीलकं हौमिति तत्त्वं चतुर्वर्गसाधने मृत्युञ्जय कवचपाठे विनियोगः ॐ चन्द्रमण्डलमध्यस्थं रुद्रं भाले विचिन्त्यतं तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति ॐ जूं सह हौं शिरः पातु देवो मृत्युञ्जयो मम ॐ श्रीं शिवो ललाटं मे ॐ हौं भ्रुवौ सदाशिवः नीलकण्ठोऽवतान्नेत्रे कपर्दीमेवताच्छ्रुति त्रिलोचनोऽवताद्गण्डौ नासां मे त्रिपुरान्तकः मुखं पीयूषघटभृत् ओष्ठौ मे कृत्तिकाम्बरः हनुं मे हाटकेशनो मुखं बटुकभैरवः कन्धरां कालमथनो गलं गणप्रियोऽवतु स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु नखान्मे गिरिजानाथः पायादङ्गुलिसंयुतान् स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम कुक्षिं कुबेरवरदः पार्श्वौ मे मारशासनः सर्वः पातु तथा नाभिं शूलीपृष्ठं ममावतु शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पायात् ऊरू मेन्धकघातकः जागरूकोऽवताज्जानु जङ्घे मे कालभैरवः
गुल्फोपायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु पादादिमूर्धपर्यन्तम् अघोरः पातु मे सदा शिरसः पादपर्यन्तम् सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः पूर्वे बलविकरणो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथो ह्युत्तरे मां मनोन्मनः ऐशान्यामीश्वरः पायात् आग्नेयामग्निलोचनः नैररित्यां शम्भुरव्यान्मां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दश दिक्षु सदा पातु महामृत्युञ्जयश्च मां रणे राजकुले द्यूते विषमे प्राणसंशये पायात् ॐ जुं महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सर्वेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मां महोमयः सर्वदा सर्वतः पातु ॐ जुं सौः मृत्युञ्जयः इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदैवतं य इदं च पठेन्मन्त्री कवचं वार्चयेत् ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः रणे धृत्वा चरेद्युद्धं हत्वा शत्रूञ्जयं लभेत् जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखी पुनः महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात् सर्वं तत्प्रशमं याति मृत्युञ्जयप्रसादतः धनं पुत्रान् सुखं लक्ष्मीं आरोग्यं सर्वसम्पदः प्राप्नोति साधकः सद्यो देवी सत्यं न संशयः इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिवत् श्रीमहामृत्युञ्जय देवाय नमः। अथ श्रीकालभैरवाष्टकम् देवराजसेव्यमान पावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथकालभैरवं भजे भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथकालभैरवं भजे शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथकालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं
भक्तवत्सलं स्थितं समस्तलोकविग्रहम् विनिक्वणन् मनोज्ञहेमकिङ्किणीलसत्कटिं काशिकापुराधिनाथ कालभैरवं भजे धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलम् काशिकापुराधिनाथ कालभैरवं भजे रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालदंष्ट्रमोक्षणं काशिकापुराधिनाथ कालभैरवं भजे अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकाधरं काशिकापुराधिनाथ कालभैरवं भजे भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथ कालभैरवं भजे कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनम् शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाङ्घ्रिसंनिधिं ध्रुवम्